तमेव तमेव रंगो चतुर्भुज त्वमेव
सर्वं पापं विभोति। ॐ जलेन शीतलीकरणम् ॐ जतो यदः समेहसे ततोऽनोऽभयं कुरु शन्नः पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। हरिः ॐ मम पुरुषाय विद्महे नीलवर्णाय धीमहि तन्नो वरुणः प्रचोदयात्। श्रियां भागीरथ्यै च विद्महे पापमन्त्रै च धीमहि तन्नो नाना सुगंधि पुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मय दत्तो गृहाणां परमेश्वरी रूपद्वा प्रार्थये।